सर्वेषां भाषाकौमुदी यूट्यूब माध्यमाय सर्वेभ्यो स्वागतम्। अद्यतः वयम् अहं भवान् भवति एषः सः एषा सा एतत् तत् एवं केचन शरीराङ्गानि च अभ्यसितवन्तः। अधुना केचन क्रियापदानाम् अभ्यासं कुर्मः। अहम् इति सर्वनामशब्देन क्रियापदानां प्रयोगं करणीयं चेत् क्रियापदानाम् अन्त्ये मी इति प्रत्ययस्य प्रयोगं भवति। यदा अहं पश्यामि, यदि किमपि सर्वनामशब्दस्य प्रयोगं करणीयं चेत् क्रियापदानाम् अन्त्ये ति इति प्रत्ययं भवति। यदा सः पश्यति, एषः पश्यति, एवं विधेन। यदार्थे भवान् अथवा भवति इति सर्वनामयोः पार्श्वे क्रियापदानाम् अन्त्ये सि इति प्रत्ययस्य आवश्यकमस्ति। परं सम्भाषणाय वयं संस्कृतस्य अध्ययनं सुलभतया करणीयम्। अतः तत्र सि प्रत्ययस्य स्थाने ति प्रत्ययमेव प्रयोगयितुं शक्यते। अहं पश्यामि, सः पश्यति, अहं भाषयामि, सः भाषयति, अहं शृणोमि, सः शृणोति, अहं पाठयामि, सः पाठयति, अहं पठामि, सः पठति, अहम् उत्तिष्ठामि, सः उत्तिष्ठति, अहम् उपविशामि, सः उपविशति, अहं गायामि, सः गायति, अहं खादामि, सः खादति, अहं चरामि, सः चरति। अहम् अद्यतनकक्षायां संस्कृतभाषायामेव पाठितवती। किमर्थमिति चेत् वयं यां भाषां भाषयितुम् इच्छामः तामेव भाषां श्रवणीयं, तथैव भाषणीयम्। तेनैव भाषाम् अभ्यसितुं, ज्ञातुं, भाषयितुं च शक्नुमः। पुनर्मिलामः।